पापं शमी शत्रु विनाशने अर्जुनस्य धनुर्धारे रामस्य प्रियदर्शिने शिमीं कमलपत्राक्षीं शिमीं कटकधारिणीं आरोहतु शिमीलक्ष्मी नृणाम् आयुष्य वर्धनीं नमो विश्वास वृक्षाय पार्थ शस्त्रास्त्र धारिणे त्वत्तः पत्रं प्रतीक्ष्यामि सदा मे विजयी भव धर्मात्मा सत्यसन्धस्य रामो दाशरथिर् युधि पौरुषे च अप्रतिद्वन्द्वो शरैनं जहि रावणम् अमङ्गलानां विध्वंसीं दुष्कृतस्य च नाशनीं दुष्स्वप्न हारिणीं धन्यां प्रपद्येऽहं श्रीं शुभां